शावायाभ्यन्तरशुचिः। ॐ पुण्डरीकाक्षाय पुनातु। ॐ पुण्डरीकाक्षाय पुनातु। ॐ पुण्डरीकाक्षाय पुनातु। ॐ केशवाय नमः। ॐ माधवाय नमः। ॐ नारायणाय नमः। ॐ गोविन्दाय नमो नमः। तो इधर ही आ जाओ, ये देखिएगा ना। नहीं लाया अंदर कमरे में जो जर्मन के बड़े बड़े रखे हैं, राघव चले जाओ, एक कटोरी में थोड़ी सी भस्म। अरे बात नहीं, उसको ढक के बैठो, ऐसे मत बैठो, ये मच्छर तुमको पूजा करने देंगे। ढक के बैठ। हाँ, एक तो पूरी खुली है, पीछे कहीं अच्छा लगते हैं। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं चिदं वच्मि सत्यं वच्मि अवतां माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानोशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि समन्तात् त्वं मनमयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वां जगदिदां तत्तो जायते सर्वां जगदिदां तत्तिष्ठति सर्वां जगदिदां तलयमिष्यति सर्वां जगदिदां तय प्रत्येति त्वं भूमिरापो नलो नलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्वसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रस्त्वं ब्रह्म भूर्भुवस्सुः पूर्वमुच्चार्य वर्णादिं अनुस्वारः परः हृदयं एतत्त्वं मनुष्यरूपं पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारं शान्तिरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि शैषा गणेशविद्या गणकऋषि निश्चित गायत्री छन्दः श्री महागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तां चतुर्हस्तं पार्श्वं कुशधारणम् अभयं वरदमहस्तै विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पैः सुपूजितं भक्तानुकन्दनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात्परम् एवं जायते यो नित्यं स योगी योगिनां वरः। नमो भारते नमो भगवते नमः प्रमद्वते नमस्ते शूलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरमूर्तये नमो नमः। ओम ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा निर्वर्चो ज्योतिर्वर्तः स्वाहा सूर्यो वर्चो ज्योतिर्वर्तः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। ओम भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां निर्याघोरा दीपज्योते नमोऽस्तुते। ओम भूर्भुवस्सः दीपस्य देवतायै नमः। ध्यानार्थे गन्धक्षतपुष्पाणि समर्पयामि। नमस्करोमि। सब पूजन करने के बाद स्वस्त्ययन के बाद फिर गणपति धर्म का पाठ होगा। नहीं, मैं चालू कर दी गुरु जी, मेरे को मालूम नहीं था कि पाठ होने वाला है। जी। याद रखना, स्वस्ति वाचन के बाद करना। जब तक भाई गणपति की वाहन है ना जी जी, जब तक इस सारा तब तक से इसका उपयोग नहीं कर सकते ना जी। भगवान सूर्यदेव करना। ओम कृष्णेन रजसा वर्माणो निवेशयन्नमतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्। ओम स पवित्र सूर्यनारायणाय नमः। ध्यानं समर्पयामि। ध्यानार्थे गन्धक्षत पुष्पाणि समर्पयामि। नमस्करोमि। गुरु महाराज का ध्यान। ओम अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। ओम गुरुब्रह्मा गुरुविष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। ओम भूर्भुवः श्री गुरुचरणकमलेभ्यो नमः। ध्यानं समर्पयामि। ध्यानार्थे गन्धक्षत पुष्पाणि समर्पयामि। नमस्करोमि। जी जी गुरु जी। ओम मानो वदाकृतमोजन्तो विशतो लतासो अपरीतासो विदः देवानो यथा सदमिदवृदे असन्नप्रायुगो रक्षितारो दिवे दिवे देवानां वदासुमते तेजो यथा देवानां पुंसातिरविनो निवर्तताम् देवानां सख्यमुपसेदिमा वयं देवान् आयोः वज्रान्तु जीवसे तान् विदाहु महे वयं भगं मित्रमदितिं दक्षिमश्रीरम् अर्यमणं वरुणागुं सोमशिना सरस्वती नः सुभगामयस्कर तन्नो वातो मयो भुवातो वेदजनतन माता पृथिवी च पितायो तद्ग्रावाणः सोमसुतो मयो भुवत्सदश्विना शृणुतं दिग्णया युवम् रमीशानं जगतसुखस्पतिं धियं जिनममवशेहुमहे वयम् गोपालो जता वीरसाम सदवृधि रक्षिता वायुरदब्धा स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु बृहस्वामरुतः वृष्णिमातरः शुभं जावानो विदते कुजमयः अग्निर्जीवामनिवः सूर्यचक्षसो विश्वेनो देव हविषागमन्निह भद्रां कणेभिः शृणुयाम देवा भद्रां पश्येमा च विजयत्राः स्थिरैरङ्गैस्तुष्टुवापुंसनो वेव्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा यत्राण चक्राजरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिकतायुर्गन्तो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जगदिन्नो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः शान्तिर्भवतु। ॐ श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ शशिपुरन्दराभ्यां नमः। ॐ मातृपितृशरणकमलेभ्यो नमः। ॐ ॐ ईश्वरदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ वास्तुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं मारुं सुमुखस्य एकदन्तस्य कपिलोदकर्णिकः लम्बोदरस्य विघ्नो विनाशो विनायकः धूम्रकेतुर्नकालक्षो बालचन्द्रो गजाननः द्वादशेतानि नामानि या पठेत् यादवि विद्यारम्भे विवाहे च प्रवेशे निर्गमे च संग्रामे संकटे चैव विघ्नस्य न जायते। शुक्लां वरदं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्ते। अभिष्टासिद्ध्यर्थं पूजितो या सुरासुरैः सर्वविघ्नस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां ते भगवान् मङ्गलाय तनोहरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे स्मरामि। लाभस्तेषां जयस्तेषां कुलस्तेषां पराजय येषां बुद्धिमरस्यामो हृदयस्थो जनार्दन। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो ध्रुवानि धर्मधर्मः। अनन्याश्चिन्तयन्तो मां ये जनाः परिपासते तेषां नित्याभियुक्तानां योगक्षेमं भ्राम्यं। यत्र सकलकल्याणं भाजनं यत्र जायते पुरुषं सत्यं नित्यं भजामि शरणं हरिं। सर्वे प्रारम्भकार्येषु नयश्री भुवनेश्वरः देवादिशङ्करादित्यं रमेशाय जनार्दन। विशेषं माधवं रुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां भवानीं मणिकर्णिकं वक्रतुण्डमहाकाय निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं कुरुं ब्रह्म विष्णु महेश्वरं सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये। ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ आदिदेवचरणकमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ वास्तुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ सिद्धिबुद्धिसहिताय ॐ विष्णु विष्णु विष्णुः श्रीमद्भगवतो महापुरुषस्य वैष्णवराज्ञा प्रवर्तमानस्य अद्य श्रीरामनवमीपरार्धे श्वेतवाराह कल्पे जम्बूद्वीपे आर्यावर्ते देशान्तर्गत ब्रह्मवर्ते विदेशे मध्यदेशे मध्यप्रदेशे पुण्यप्रदेशे गङ्गा यमुनो पश्चिमदिग्भागे नर्मदाया उत्तरे सोनी नगरे अम्बिका कालोनी क्षेत्रे देवदेविकानां चरणसन्निधावसिन् वर्तमाने 2077 विक्रमाब्दे बौद्धावतारे प्रभवादि षष्टिसंवत्सराणां मध्ये प्रमादीनां संवत्सरे सूर्योत्तरायणे ग्रीष्म ऋतौ महामाङ्गलप्रमासोत्तमे मासे आषाढमासे कृष्णपक्षे बुधवासरे पञ्चमीयां पुण्यतिथौ बुधवासरे शेषेषु ग्रहेषु श्रवणनक्षत्रे ऐन्द्रयोगे पौनौ प्रान्ते जयकुलकाण्या मकर राशि प्रान्ते कुंभ राशि स्थिते श्री चन्द्रे वृषभ राशि स्थिते श्री सूर्ये मकर राशि स्थिते देवराजगुरौ शेषेषु ग्रहेषु यथा यथा राशिस्थानशेषु षष्ठु एवं ग्रह गुणगण विशेषण विशिष्टायां शुभ पुण्यतिथौ अमुक गोत्रोत्पन्ना अपने गोत्र का नाम अपना नाम फिर भारद्वाज गोत्रोत्पन्नः जानकी वल्लभ मिश्र प्रतिनिधि रूपेण श्री भगवते साम्ब सदाशिव पूजनं श्री ललिताम्बा देवी पूजनं रुद्राभिषेकं गणानां त्वा इत्यारभ्य रसेनाभिषेकते इत्यर्थं रुद्राभिषेकं यथालब्धोपचार पूजनम् अहं करिष्ये। निर्विघ्नता सिद्ध्यर्थे महागणपति स्मरणं जगदम्बिका स्मरणम् अहं करिष्ये। चावल धरे, याद रखिए संकल्प हाथ में अक्षत ओम गणानां भवामहे प्रियाणां त्वा प्रियपतिगुं भवामहे निधीनां त्वा निधिपतिगुं भवामहे वसो मम आनुजानिकमजासिगमदम्म ॐ अम्बे अम्बिकम्बालिके नमानयति कशन सहस्रशिखः सुभद्रिकां कान्तीलवासिनीम् ओम भूर्भुवस्सः नमः ध्यानार्थी सर्वोपचारार्थी गन्धक्षतपुष्पाणि समर्पयामि नमस्करोमि। ऊपर जल छोड़ो, बेलपत्र ले लो आप, ध्यान करेंगे। ओम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशिवपरावीतिहस्तं प्रसन्नं पद्मासीनं समन्तासस्तुतिमर्गणैर्वाकृतिं विश्वाद्यं विश्ववन्द्यं निखिलवयनं पञ्चवक्त्रं त्रिनेत्रम्। ओम भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। ध्यानार्थी गन्धक्षतपुष्पाणि बिल्पत्राणि समर्पयामि। फूल ले लो। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमिति एव विभावै भवानीम्। ॐ भूर्भुवस्सः ललिताम्बायै नमः। ध्यानार्थे गन्धक्षतपुष्पाणि समर्पयामि। नमस्करोमि। नमः पार्वतीपतये। हर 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 महादेव। एक बार जल चढ़ाओ। बोलो पाद्य अर्घ का मंत्र उसमें लिखा है, शंकर जी की पूजा में लिखा है। तुम्हारी रुद्री का एतावानस्य ओम एतावानस्य महिमातो जायांस्य पूरुकः पादोऽस्य विश्वाभूतानि त्रिपादशामृतं दिवि। ओम भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। पाद्योपाद्यं समर्पयामि। अब अर्घ बोलो वाला और उसको चलाओ, अर्घ बोलो उसके बाद वाला मंत्र। ओम त्रिकालोर्वा उदयतरुणः पादोऽस्येह भवत् पुनः ततो विपं व्याक्रामतशासनानि शनैरभि। ओम भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। हस्त्योरर्घ्यं समर्पयामि। आचमनीयं जलं समर्पयामि। उसके बाद ॐ ततो विराट जायत विराजो हरिपूरुकः सजातो अर्घ्यश्च पश्चात् भूमिमतो पुरः। ॐ भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। आचमनीयं जलं समर्पयामि। अब जल से स्नान। तस्माद् सर्वभूतः संभृतं प्रकटाद्यं वसुस्तां चक्रे वायव्यानारण्या ग्राम्याश्च। ओम भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। जलस्नानं समर्पयामि। दूध पंचामृत ये जी बनाना है, बनाना खाली है, ऊपर खाली में उसमें थोड़ा सा दूध डाल, आधा दूध डालना। बेटा बाद में लगेगा, बाद में लगेगा, पहले दूध चढ़ाना। ॐ पयः प्रदिव्यां पयोपदीपो पयोदिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशः सन्तु मह्यम्। ॐ भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि। दही ले लो, थोड़ा सा उसमें दही डाल दो, वो पंचामृत डाल दो। ॐ दधिग्रावनो अहारिकं जिष्णोरसवस्य वाजिनः सुरभिनो मुखाकरत्रण आयुगं हितारिकत। ॐ भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि। कटोरी में लगा दो, लगा दो। ॐ घृतं मिमीक्षे घृतमस्य योनिर्घृते सितो घृतं वस्य धाम अनुपवदमावह मादयस्व स्वाहा घृतं मृगववक्ष्यव्यम्। ॐ भूर्भुवस्सः भगवते साम्ब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। हाथ पोंछ लो। शहद। ॐ मधुवातारितायते मधुचरन्ति सिन्धवः माध्वीनः सन्तोपदीः मधुनाथमुदोपदो मधुमत्पाणिमग्वङ्गजः मधुजौरस्तूर्णः पिता मधुमानो वनस्पतिर्मधुमान् अस्तु सूर्यः माध्वीनः। ॐ भूर्भुवः साम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। ॐ अपाद्वं रसमुदवै सद्वं सूर्ये सन्तद्वं समाहितं मा अपाद्वं रसस्य यो रससम्भो ग्रहणामुत्तममुपयामि गृहीतो इन्द्राय त्वा जुष्टं ग्रहणामेकते योनिरिन्द्राय त्वा जुष्टतमम्। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदकस्नानं समर्पयामि। पूरा उसको थोड़ा सा बचा लेना तो थोड़ा आधा बचा लेना, कटोरी से चखाओ, कटोरी से चखाओ, हाँ वैसे ही। ॐ पञ्चनद्यः सरस्वतीमभियन्ति सस्रोतसः सरस्वती पञ्चदासु देशे भवसरित। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानम्। ॐ औषधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजित्वरीरवीरुदः पारयिष्णवः। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। लिप्ताम्बायै नमः। पुष्पसारिस्नानं समर्पयामि। पुष्पसारिस्नानान्ते शुद्धोदकस्नानं समर्पयामि। एक कटोरी ले लो, ये शक्कर वाली पूरी खाली कर लो ना, पंचामृत में खाली कर लो, पंचामृत में उसमें थोड़ी सी भस्म घोल लो, पानी डाल, 3-4 दाने डाल, शंकर जी भस्म का। ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। अघोराय नमः। भस्मस्नानं समर्पयामि। भस्मस्नानान्ते शुद्धोदकस्नानं समर्पयामि। वो कटोरी को धो लो। उसमें थोड़ा सा अष्टगंध डाल के थाली में रखा है और थोड़ा सा वाले कर लेंगे। पानी डाल दो। ॐ त्वां गन्धर्वाग्न स्वामिन्द्र स्वां बृहस्पतिः त्वामुपदे सोमो राजा समुच्यत। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकस्नानं समर्पयामि। थोड़ी सी हल्दी लो और शंकर जी को लगाओ। ॐ अग्वंशुनाथे अग्वंशुः प्रयच्छतां परुगा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। उद्वर्तन स्नानं समर्पयामि। उद्वर्तन स्नानान्ते शुद्धोदकस्नानं। अभी नहीं धोना ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्य आश्विनाः श्वेतः श्वेताक्षोरुणसे रुद्राय पशुपतये कर्णायामा अवहिता रौद्रा नभो रूपाः पार्जन्याः। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। ॐ भोली धागा और कच्चा सूत का गोला दे दो, दोनों दे दो, दोनों दे दो। ॐ ततो विराट जायत विराजो अधिपूरुषः सजातो अत्यरिच्यत पश्चात् भूमिमसो पुरः स्वाहा। ॐ तस्मात् जात सर्वभूतः संवृतं पृथदाज्यं मा पशुस्तांशग्रे वायव्यानारण्या ग्राम्याश्च ये। ॐ जुवा सुवासः परिवीत आगसा उश्रेयान् भवति जायमानः तं धीरासः कवय उन्नयन्ति स्वाद्यो मनसा देवजन्तः। ॐ सुजातो ज्योतिपाद सर्ववरूतमासदस्वः वासो अग्ने विश्वरूपत्वं संवयस्वभावसो। ॐ पूर्वसभवते साम्ब सदाशिवाय नमः। वस्त्रोपस्त्रं समर्पयामि। वस्त्रान्ते आत्मनीयं जलम्। अब इस चीज़ को समझो। अब भी तुमने क्या करे, कपड़े पहना, फिर कपड़े के ऊपर पानी डालेंगे, कपड़े होगा गीले, जल यहाँ छोड़ते, जब भी आचमनी जल छोड़ेंगे यहाँ छोड़ेंगे, ठीक है। ये शंकर जी। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्यजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं परमस्तु तेजः। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयं जलम्। ॐ गन्धद्वारां दुरादर्शां विषपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियम्। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। वस्तुगन्धि लगाओ। चन्दानुलेपनं समर्पयामि। नहीं जल्दी भस्म लेके शंकर जी को चढ़ा। ॐ प्रसद भस्मनाजो निमपश्य पृथ्वीमग्ने साध्वं श्रीजमातविष्टं ज्योतिष। भस्म उनको नहीं लगा। भस्मं समर्पयामि। भस्म अक्षत। ॐ अक्षन्नमी मदन्त्यव प्रिया अधूपद अस्तोपद शोभानवो विप्राणविषयमति जोजानविन्द्रते हरि। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। अक्षतान् समर्पयामि। दोनों जगह। ॐ ओपदीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजित्वरीरवीरुदः पारयिष्णवः। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। पुष्पमालां समर्पयामि। बेलपत्र। ॐ नमो विल्मने च कवचिने च नमो वर्मिणे च वरुदिने च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। बिल्वपत्राणि समर्पयामि। ॐ शन्नो देवीरभिष्टया आपो भवन्तु पीतये संजोरभिश्रवन्तु नः। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। समीपत्रं समर्पयामि। ॐ सिन्धोरिव प्रार्थने सूदनाशो वातप्रमीय पतयन्ति देवाः धारा अरुगोणवारि साक्षादिन्दन्भिः ब्रह्ममानः। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। सिन्दूरं समर्पयामि। हल्दी कुमकुम गुलाल अभ्रक ये दोनों जगह शंकर जी को भी। ॐ ऐरिभोगैः परयेति वाहं जाया हेतिं परिवादमानः हस्तघ्नो विश्वावयुनानि विद्वान् पुमान् सम्परिपातु विश्वतः। ॐ भूर्वः भगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। नानापरिमलद्रव्याणि समर्पयामि। आ जाओ आ जाओ। रुई रखी। ॐ श्रियै स्वाहा। ॐ अश्वपूर्वां रथमध्यां हस्तिनाद प्रमोदिनीं श्रियं देवी भवये श्रीमादेवी सुखदां मा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ भूर्भुवः भगवते साम्ब सदाशिवाय नमः। सुगन्धिद्रव्यं समर्पयामि। हाथ में अक्षत लो थोड़ी सी, उसमें चंदन, उंगली में ऐसे चंदन लेके लगा। बोलो एकादश रुद्र। बोलते बोलो। अरे वही है, उसी का ये फोटो था। ओम ईशानाय नमः। एक ईशाना कहाँ से आ गया? घोराय नमः। एकादश रुद्र लिखा होगा और पीछे जाओ तुम गलत पेज नंबर इसमें लिखा कितना है? 40। जी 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 चल रहा है। ओम अघोराय नमः। ओम पशुपतये नमः। ओम सर्वाय नमः। ओम विरूपाक्षाय नमः। ओम विश्वरूपे नमः। ॐ त्र्यम्बकाय नमः। ॐ कवर्दिने नमः। ॐ भैरवाय नमः। ॐ शूलपाणाय नमः। ॐ ईशानाय नमः। ॐ माहेश्वराय नमः। ॐ उमाय नमः। ॐ शङ्करप्रियाय नमः। ॐ पार्वत्यै नमः। ॐ गौर्यै नमः। ॐ काल्यै नमः। ॐ कलिन्ध्यै नमः। ॐ कोट्याय नमः। ॐ विश्वधारण्यै नमः। ॐ हं नमः। ॐ ह्रीं नमः। ॐ गन्धदेव्यै नमः। मोबाइल रखो और किताब रखी तो है संग किताब से बोलो है। नैवेद्य रखो सामने। लाओ फोन दे दो तुम्हारा। नहीं फोन से मत कल साइड में रखो। हाँ बिल्कुल डांटेंगे फिर नहीं। वो आरती रखी हुई है, दो आरती बनी होगी, एक ही है। हाँ तो एक ये वाली जला लो और धूप बत्ती रखी होगी उसकी, वो भी रखी होगी स्टैंड, वो गोल वाला होगा नहीं बत्ती वाला। चलो पहले धूप बत्ती जलाओ, पहले धूप बत्ती दो, दीपक में भी जला दो। इसको थोड़ा सा देख के अपने पास रखो और आराम से पढ़ना सीखो। उच्चारण करेंगे, भैरवाय लिखा है तो भैरवाई नमः बोलना है कि ध्यान से देखो कहाँ कौन सी मात्रा है, क्योंकि मैं भी अभी चलो कल से या परसों से मैं भी यहाँ से चला जाऊँगा, तुम लोग को कराना चाहिए और गाली रखा है इसलिए ध्यान से उसकी आवृत्ति कर लेना है आराम से। घंटे नीचे नहीं रखते, गाली खाओगे खाली ऐसे फूल के ऊपर रखना है। ओम धूर्वति धूर्वधूर्वन्तं धूर्वतं ज्योतिष्मान् धूर्वतितं धूर्वयं वयं धूर्वामः देवानामतिगणितमद्यं गणितमं भक्तितमं दुष्टतमं देवभूतमं। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः नमः। धूपं आघ्रापयामि तथा दीपं गन्धाक्षतैः सम्पूज्य पहले जल उतारो, चंदन लगा। ओम चंद्रमा मनसो जातचो सूर्यो अजायत श्रोताद्वायुप्राणचमसागनिर्जायत। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः। दीपं दर्शयामि, आरार्तिकं समर्पयामि, जलेन शीतलीकरणं, देवाभिवंदनं देव्याभिवंदनं। उधर आगे रखो, अब आगे रख दो सब। हाथ ले लो, प्रसाद का भोग लगाओ, हाथ लगाओ। ओम नाभ्याहारीरन्तरिक्षं लोकान् अकल्पयन्नः। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः। नैवेद्यं निवेदयामि, आचमनीयं जलं समर्पयामि, मध्ये पानीयं समर्पयामि, उत्तराभूषणं समर्पयामि। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः। ललिताम्बायै नमः। नैवेद्यं निवेदयामि, आचमनीयं जलं समर्पयामि, मध्ये पानीयं समर्पयामि, हस्तप्रक्षालनं प्रक्षालनम् आचमनीयं जलं समर्पयामि। दोनों उंगली में चंदन। ओम अग्वंसुनाते अग्वंसुः प्रयच्छतां परुषा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः। करोद्वर्तनार्जनानुलेपनं समर्पयामि। अच्छा छोड़ दो, फल तो नहीं है। ओम ओम जाः फलनीर्जाः फला पुष्पा जाति पुष्पणीः बृहस्पति प्रसूतास्थानो मुञ्चन् त्वं रसः। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः। ललिताम्बायै नमः। ऋतुफलानार्थे अक्षतां समर्पयामि, आचमनीयं जलं समर्पयामि। तो लौंग इलायची इसमें डाल और अच्छा छोड़ देना। अच्छा इधर अलग से सुनिए, एक लौंग इलायची कटोरी में डाल। ओम जपुरुषेण हविषा देवायमतन्वत वसन्तोषासीराज्यं ग्रीष्मरिद्मः शरद्वतिः। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः। ललिताम्बायै नमः। मुखवासार्थे सफलताम्बूलं पुंगिफलानार्थे अक्षतां समर्पयामि। ओम अच्छा छोड़ दो, फिर 10 किलो कितनी है किसी दोस्त। ओम हिरण्यगर्भः समवर्धताग्रे भूतस्य जातः पतिरेक आसीत् स दधार पृथिवीं जामुते मां कस्मै देवाय हविषा विधेम। ओम भूर्भुवः भगवते साम्बसदाशिवाय नमः। ललिताम्बायै नमः। कृतायाः पूजायाः सद्गुणार्थे दक्षिणां समर्पयामि। कपूर के दिया मिट्टी का दिया वही वाला। चलो उसी में एक कपूर स्टील की थाली रखी नहीं, वो इसमें जलाओ ना, वो इसका वो है ना कपूर आरती वाला, उसमें जलाओ एक कपूर। कृष्णाय दया स्वाहा। ओम नमो ओम नमः कृष्णाय दया भावते सद्गुणां पदये। ओम निगत्वं अभिसंगर्वगणात्मं आत्मगणे प्रजागणे पशुगणे लोकचन्द्रवयगणे अनेन प्रजां बहुलां मे करोत्पन्नं पयोहेतुं अस्मात्। ओम आरात्रि पार्थिवं गजः पितुर्तालिकामभिः शिवः तथा आत्वेकं वर्तते तमः पूर्वसभगुते साम्ब सदाशिवाय नुलतां वायु नमः। आरार्तिक्यं समर्पयामि, कर्पूनिराजनं समर्पयामि, जलेन शीतलीकरणं देवाभिवन्दनं देव्याभिवन्दनम् आत्माभिवन्दनं च। देवी भैया वो आपकी सिगरेट पूरा जला दोनों लग इधर एकदम अच्छी लो आपकी। ओम नमो विष्णुद्भो विद्यद्रष्टभो नमो नमः सुपद्भो जागृद्रष्टभो नमो नमः सयानेभ्य आसीनेभ्यष्टभो नमो नमः। दोनों हाथ में अक्षत पुष्प लेने प्रार्थना करेंगे। स्वाहा। ओम नमः सवाभ्यः ओम वंदे देवमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यशशाङ्कवहनिनयनं वंदे मुकुन्दप्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शङ्करम्। ॐ देवी प्रपन्नार्ते हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरि देवी चराचरस्य। ओम पूर्वसभगवते साम्ब सदाशिवाय नमः। ललिताम्बायै नमः। प्रार्थनापूर्वक मन्त्रोष्पाञ्जलिं नमस्कारान् समर्पयामि। नमः पार्वतीपतये हर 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 महादेव। विशेष पूजन फिर से अक्षत ले लो। ईशानाय नमः। भगवान के अंगों का पूजन है। ओम ईशानाय नमः पादौ पूजयामि। ओम शंकराय नमः जंघे पूजयामि। ओम शिवाय नमः जानुनी पूजयामि। ओम शूलपाणये नमः गुल्फौ पूजयामि। ओम शंभवे नमः कटी पूजयामि। ओम स्वयंभुवे नमः गुह्यं पूजयामि। ओम महादेवाय नमः नाभिं पूजयामि। ओम विश्वकर्त्रे नमः उदरं पूजयामि। ओम सर्वतोमुखाय नमः पार्श्वे पूजयामि। ओम स्थाणवे नमः स्तनौ पूजयामि। ओम नीलकंठाय नमः कंठं पूजयामि। ओम शिवात्मने नमः मुखं पूजयामि। ओम त्रिनेत्राय नमः नेत्रे पूजयामि। ओम नागभूषणाय नमः शिरः पूजयामि। ओम देवाधिदेवाय नमः सर्वांगं पूजयामि। गणों का पूजन। नमः नमः गणपति नमः। ओम गणपते नमः। ओम कार्तिकाय नमः। ओम पुष्पदंताय नमः। ओम कपर्दिने नमः। ओम भैरवाय नमः। ओम शूलपाणये नमः। ओम ईश्वराय नमः। ओम दंडपाणये नमः। ओम नंदिने नमः। ओम महाकालाय नमः। अब अष्टमूर्तियों का। ओम सर्वाय क्षितिमूर्तये नमः। ओम भवाय जलमूर्तये नमः। ओम रुद्राय अग्निर्मूर्तये नमः। ओम उग्राय वायुमूर्तये नमः। ओम भीमाय आकाशमूर्तये नमः। ओम पशुपतये यजमानमूर्तये नमः। ओम महादेवाय सोममूर्तये नमः। ओम ईशानाय सूर्यमूर्तये नमः। च हाथ में जल दे। नमो वर्गाय च नमो वाक्याय च वाक्याय स्वाहा। अष्टोत्तर शतम नमो वाक्याय च विनियोग बोलो उसका बने बोलते। ओम अस्य श्री शिवाष्टोत्तर शतनाम मंत्रस्य नारायण ऋषि अनुष्टुप् छन्दः श्री सदाशिवो देवता गौरी उमा शक्ति श्री सांब सदाशिव प्रीतये अष्टोत्तर शतनामभिः शिव पूजने विनियोगः। ध्यान बोलते बने। ॐ शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रित्रयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। अक्षत रखना पूरे हाथ कटोरी से रखना है। दो दाने थोड़े दाने बोलो बनेगा। ॐ शिवाय नमः। ॐ महेशाय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणिने नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शितिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ शर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शिवप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामरये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ नलावटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधे नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषङ्गाय नमः। ॐ वृषभरूढाय नमः। ॐ भस्मोद्धूलित विग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ स्वरमयाय नमः। ॐ नमः। ॐ शिवाय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमलोचनाय नमः। ॐ सूर्यलोचनाय नमः। ॐ अग्निलोचनाय नमः। ॐ हविर्यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धर्षाय नमः। ॐ गिरिशयाय नमः। ॐ गिरीशाय नमः। ॐ अनुघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भार्गवाय नमः। ॐ गिरिनन्दिने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवाससे नमः। ॐ पुराराते नमः। ॐ भगवते नमः। ॐ ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतन्वे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरुवे नमः। ॐ ओंकारेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूपतये नमः। ॐ स्थाणवे नमः। ॐ अरुणाय नमः। ॐ दिगंबराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपराशुवे नमः। ॐ अजपाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ प्रभवे नमः। ॐ एकदन्ताय नमः। ॐ अग्रहाय नमः। ॐ दक्षस्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रहृदे नमः। ॐ अभ्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेशाय नमः। अपने फूल लो। देखो ये पंचवक्त्र पूजन पूरा मंत्र नहीं बोलना, सबसे नीचे में लिखा ना ओम सद्यो जाताय पश्चिम वक्त्राय नमः। पश्चिम वक्त्र में छोड़ो, पश्चिम वक्त्र मतलब ये पश्चिम दिशा है। फिर उसके बाद दूसरा वाला उत्तर वक्त्र, ओम वामदेवाय उत्तर वक्त्राय नमः उत्तर। फिर तीसरा लो पूर्व दक्षिण वक्त्र, ओम अघोराय दक्षिण वक्त्राय नमः। तुम्हारे सामने आएगा पूर्व वक्त्र, ओम तत्पुरुषाय पूर्ववक्त्राय नमः। अब ऊर्ध्ववक्त्र, ओम ईशानाय ऊर्ध्ववक्त्राय नमः। तर्पण पूजा नहीं है किताब में, मैंने भी दूसरी किताब से लिखा। आपने अच्छा किया। शंकर जी के ऊपर ऐसा हाथ रखना, वो पानी डाल के जाना हाथ में पानी, शंकर जी के ऊपर फिर से जाना। ओम भवदेवं तर्पयामि, ओम सर्वं देवं तर्पयामि, ओम ईशानं देवं तर्पयामि, ओम पशुपतिं देवं तर्पयामि, ओम अग्रं देवं तर्पयामि, ओम रुद्रं देवं तर्पयामि, ओम भीमं देवं तर्पयामि, ओम महन्तं देवं तर्पयामि, ओम भवस्य देवस्य पत्नीं तर्पयामि, ओम सर्वस्य देवस्य पत्नीं तर्पयामि, ओम ईशानस्य देवस्य पत्नीं तर्पयामि, ओम पशुपतेर्देवस्य पत्नीं तर्पयामि, ओम रुद्रस्य देवस्य पत्नीं तर्पयामि, ओम भीमस्य देवस्य पत्नीं तर्पयामि, ओम महतो देवस्य पत्नीं तर्पयामि। नमः पार्वतीपतये हर हर महादेव। न्यास। ॐ मनो ज्योतिर्जुकृतामाजस बृहस्पतिर्जगमिमं तनोत्वरिष्टं यज्ञं समिमं ददातु विश्वे देवास इहमादयन्ताम्। ॐ प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोधग्निसमिधा जनानां प्रतिलेनुमिवायति मुखासं जहवा इव प्रभयामो जिहानाः प्रवानवः शेषतेनाकमच्च। ॐ शिरसे स्वाहा। ॐ मूर्धानं दिवो अर्तिं पृथिव्या वैश्वानरमृत आजातमग्निं कविवं साम्राजमतिथिं जनानामासन्न जनयन्त देवाः। ॐ श्रीहै ॐ वरमाणि ते वर्मणा चालयामि सोमस्वराज घृतेनानुवसम् उरोर्वलीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ कवचाय ॐ विश्वदशचुरुद विश्वतो मुखो विश्वतो बाहुरुद विश्वदस्वात् सम्बाहुभ्यन्तमति सम्पदत्रेया भूमि जनयन्देव एकः। ॐ नेत्रत्रयाय ॐ मानतोकेतनये मान आयुर्मानो गोकुमारो अश्वे पुरीरिवः मानो वीरान् रुद्रभाविनो वैरविमङ्गः सद्विद्वा हवामहे। ॐ बेलपत्र ले लो हाथ में। ॐ ध्यायेत्यं महेशं वैरतिनिगं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुभिकराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तासुतमनगणैर्यात्रिवृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निगमभयहरं पञ्चवक्त्रं त्रिनेत्रं। नमो पार्वतीपतये हर हर महादेव। न्यास नहीं करते तो न्यास बन जाता। वाले हाथ में संगी रखो, हाथ से पानी ओम नमः शिवाय। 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 नमः पार्वती हर। निधिपतिगुं हवामहे निधीनां निधिपतिगुं हवामहे वसो मम आहमजानि गर्भजमातमजानि गर्भजं गायत्री त्रिष्टुप् संयन्तत्वादिपदाय चतुष्पदा त्रिपदाय च षट्पदाः त्रिछन्दाय चतुष्छन्दाः शुचिभिः संयन्तत्वा सोमाः स छन्दसा वृत्राः स प्रमाणिकया सप्तषड्याः पूर्वेणां पदामनुष्यन्द्रा अनुपाले विरेरजो नरश्विन् ॐ जाग्रतो दूरमुदेति देवं तदुषुप्तस्य तथैवेति दूरं गमं ज्योतिषं ज्योतिरेकं तन्मेव शिवसङ्कल्पमस्तु सोमनीकिरो जगे गृह्णन्ति विदति कुटीराः जगत्पूर्वं जगमन्तः प्रजानां तन्मेव शिवसङ्कल्पमस्तु जन्मज्ञानमुदकेतो ज्योतिरन्तर्मितं प्रजासु तस्मान्नरिते किञ्च कर्म क्रियते तन्मेव शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मेव शिवसङ्कल्पमस्तु यस्मिन्नर्चः सामजजुग्गं यस्मिन् प्रतिष्ठिता रचना विवाराः तस्मिन् चित्तं सर्वमोदं प्रजानां तन्मेव शिवसङ्कल्पमस्तु सुकारतिरस्वानिवजन्मलोक्याने नीयदेवी सुभिर्वादिना इव यत्प्रदेशं जलजिलं च विश्वं तन्मेव शिवसङ्कल्पमस्तु ॐ नमः शिवाय हरिः ओम् ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः चौमेकं सर्वदा श्रेष्ठाद्यातिशब्दशाङ्गुलं पुरुषाये वेदकुं सर्वं जलभूतं यजवाप्यं उदामृतत्वशेषानो जलन्नेनातिरोहति एतावानस्मयिमातो जायाञ्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्वा उदयतुरुकः पादोऽस्येयापवत्पुनः ततो विक्रम्य ग्रामति साधिनानसिनेऽभि ततो विराजजायत विराजो दिपूरुषः तदातो अग्निश्चतपश्चातो विमलो पुरः तस्मात् जज्ञा सर्वभूताः संवृतं प्रगदाज्यं पशुसंचक्रे वायव्यानारण्यग्राम्यश्च तस्मात् जज्ञा सर्वभूतानि च समानि जज्ञे चण्डाकं जज्ञे तस्मात् केशो भयादतः गावो अजज्ञे तस्मात् तस्मात् जाता अजावयः तं जज्ञं बलैः पुरुषं जातमकृता तेन देवा अयजन्त साध्यानि शतपुरुषं यदूपतिराव्यकल्पयन् किमस्यासीत् किं बाहो किमो रूपादाहोचेत् ब्राह्मणो समुखमासीत् राजन्यः कृतः पूरुतरस्य यदवैश्यः पद्भ्यां सूत्रो अजायत चन्द्रमा मनसो जातश्चो सूर्यो अजायत श्रोतावायुः प्राणसमुखाग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्षोऽद्यौः समवर्तत भूमिर्दिशः तथा लोकान् अकल्पयन् जलपुरुषेण शोभन चर्कणीनां सङ्क्रन्दनो निमिष। विश्ववीरः चतुर्भुङ्गेन अजयदासमिन्द्रः संक्रन्दनेन निमिकेन जिष्णुना जुदकारेण दुष्यमनेन दुष्णुना तदिन्द्रेण तत्सत्त्वं युजो नरा इत्वस्तेन वृकदासायिकवस्तैः शनिकङ्गिरेवसीता पुंश्रेष्ठा युगमुनो गणेन सा पुंश्रेष्ठजित सोमभावाहुषद्युकृतन्वावृतीता बृहस्पते परिदीयारतेन रक्षो वामित्रान् अपवादगान प्रवञ्चन्त सेनाः प्रवणो युधाजयन्नस्माकमे जगतारतानामबलविराजमानोग्र अभिवीरो अभिसत्त्वासौ जाजयन्द्रमिन्द्ररथमादेशगोविदपुत्रविदं इमत्वं सजाता अनुवीरत्वं सखायत्वं अभिगोत्राणि सहसा गायमानोदयो वीर शतमन्युरिन्द्रादुष्यपरः वृतनाकाडयुद्धस्माकं सेना अवतु प्रयुक्तु इन्द्र आसन्नेता बृहस्पतिर्दक्षिणा जज्ञः पुरोहितु सोम देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो जन्तब्रह्म इन्द्रस्य प्रकणो वरुणस्य राज्ञ आदित्यानां मरुतात्मं शरदो ब्रह्म महामनसां भुवनं च वानं गोपो देवानां तामुदसात उद्धर्षमगवन्नायुधादिसत्त्वनां मामकानां मनग्वंसि उदवृत्रहान् वाजिनां वाजिनान्युद्रतानां जयतां जन्तु गोपाः अस्माकमिन्द्रः समृते कुतरेष्वस्माकं जायकवस्तायन्तु अस्माकं वीरा उत्तरे भवन्ति स्मात् उदेवा अवतावेकु अमीकां चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्याते परे अभिप्रेयर्धारच्युतम् अवसृष्टा परापदा श्रव्ये ब्रह्म सात्वं चिरे गच्छामित्रान् प्रपद्यस्व मामीकां कञ्चनोषिता प्रेता जयता नरेन्द्रो वा सर्वजश्च तु उग्रा वा सन्तु बाहवो न दृक्ष्या परेषामभ्यैति न ओजसा स्पर्धमाना तावभूवतातां तदानि अन्यो अनन्य जानान चत्रबाणा सम्पतन्ति कुमाराभिषिका एव तन्न इन्द्रो बृहस्पतिरदिति शर्मचक्षतु देवरमणाचारयामि सोमस्त्वा राजामृतेनानुवस्ताम उरोवर्यो वरुणस्ते करोतु जयन्तस्त्वानुदेवा वदन्तु ॐ साम्बसदाशिवार्पणमस्तु ॐ विराट् सौम्यं वायुर्दादस्याप्ताबलियुतं अभिरक्षति स्मरा प्रजाः बुभोगविरुधा विराजति उदक्कञ्जातवेदसं देवं वहन्ति केतवः दशे विश्वाय सूर्यं सेनाभावचक्षसा पुरण्यन्तं जनान् अनु त्वं वरुणपश्य शीतव्यापवायुर्आगता पुङ्गतेन सूर्यस्तच मध्यां प्रश्नदायं वेदक्षेत्रं देवानां सम्प्रश्नता पूर्वदा विश्वदेवता ज्येष्ठतातिं परैकदत्वं सर्विदं प्रतीचीनं प्रजनन्दोरसेतुनिम जयन्तमनुया सुवर्धस्योदयात्तस्मिगर्भा ज्योतिर्जराय रजसो विमाने इमं वीरयन्ति चित्रं देवानामुदगादरिकञ्चर्मित्रस्य वरुणास्यामेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तत्त्वश्च अनुराभिर्विदते विश्वानरः सविता देव एतु अपि च साधुबालो मस्तकः विश्वं जगदिति ते मनीषा जातस्य वृत्तहन्तुतः अविद्या सर्वं तदिन्द्र देवस्य शिरोचनं तत्सूर्यस्य देवत्तं तन्मित्रस्य वरुणस्याविचक्षे सूर्यो रूपं कृते द्यौरूपस्ते अनन्तमन्यदृशस्य बाजसंभरन्ति गणमः सूर्यवडादित्यमानसि सतो सत्रादेव महानसि मन्यादेवानां सूर्यः पुरोहितो विभुज्योतिराभ्यां त्रायन्तेव सूर्यं विश्वेदेन्द्रस्य वक्षता वसूनीजाते जनमाने ओजसा प्रतिकागन्धदीरिम अद्यादेवा उदिता सूर्यस्य तन्नो मित्रो वरुणो मामहान्तामतिदेः सिन्धोः उदद्यौः आस्येन वर्तमानो निवेशयन्तमन्येन सवितारतीमादिवो जातिभुवनादि पश्यन् ॐ साम्ब सदाशिवार्पणमस्तु। हरिः ॐ। ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यमातोदैकमे नमः बाहुभ्यां दते नमः जाते रुद्रशिवा तनूरघोरा काव्यकाशिनी तया। वाचन्तमया येषन्ता विचाकशी पुङ्गिरशन्तास्ते विवर्ग्यस्तवे शिवाङ्गिरे कृतं गुरु माहि त्वं मृगञ्जगत् शिवेन वचसा त्वागिरिशाशापरामसि जगान सर्वमी जगद्यस्मात्मं सुमनाशत अद्यवोचदधिवक्ता प्रथमो देव्यो सर्वतीनीलग्रीवो विलोहितः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय नीलुगे अतो ये अस्य सत्त्वानोहन्तेभ्यो करन्नमः प्रमुञ्चतं वनस्तं उभयोराज्ञोऽद्यमाचास्य देहस्तैकवाः परातावधूपवचन्द्रो विशल्यो जातिर्मीजुष्टमास्ते बभूवते तनु तया नमो नमो वृत्तेभ्यो हरिकेशेभ्यः पशूनां पते नमो नमः सकृन्द्राय देवतीनां पते नमो नमः हरिकेशायोपवीतिने पुष्टानां पते नमो नमः बभूषाय व्याधिने नानां पते नमो नमो भवस्यैकै जगदां पते नमो नमो रुद्राय तथा क्षेत्राणां पते नमो नमः सूताय हन्तेवनानां पते नमो नमो रोहिताय सपदे वृक्षाणां पते नमो नमो भवन्तये पदाय पते नमो नमो मन्त्रिणे भवानुजाय कक्षाणां पते नमो नमः उच्चैर्मुखाय वृन्दय देवतीनां पते नमो नमः कृष्णाय दयाभावते सत्त्वानां पते नमो नमः अभ्यादिनीनां पते नमो नमो नितङ्गिने कपाय सेनानां पते नमो नमो निचेरवे परिचराय अरण्यानां पते नमो नमो वञ्चते परिवञ्चते सायूनां पते नमो नमो निकङ्गिनाय प्रतिपदे तस्कराणां पते नमो नमः श्रीकायेभ्यो जिगात्मं सद्यो मुषदां पते नमो नमो शिवभ्यो नक्तञ्चरभ्यो विकृतानां पते नमः नमः वृञ्चानां पते नमो नमः विभुमद्यो दर्बारीभ्यश्च नमो नमः आतङ्कानेभ्यः प्रतिदानेभ्यश्च नमो नमः आयच्छद्भ्यो सद्भ्यश्च नमो नमो विशिदभ्यो विद्यद्भ्यश्च नमो नमः स्वापदेवताभ्यश्च नमो नमः शयानेभ्यः आसीनेभ्यश्च नमो नमः भवद्भ्यश्च नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमः श्वेभ्यो नमो नमः आव्यादेभ्यो विविद्यन्तिभ्यश्च नमो नमः गुणाभ्यश्च नमो नमः गणेभ्यो गणपतिभ्यश्च नमो नमो भ्रातृभ्यो भ्रातृपतिभ्यश्च नमो नमो गृहस्थेभ्यो गृहस्थपतिभ्यश्च नमो नमो विदुर्भ्यो विश्वरूपेभ्यश्च नमो नमः सेनाभ्यः सेनानिभ्यश्च नमो नमो वरदेभ्यो वरदेभ्यश्च नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च नमो नमो महेभ्यो अर्धेभ्यश्च नमो नमः नमस्तक्षभ्यो रथकारेभ्यश्च नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः विकारेभ्यः पुञ्जेभ्यश्च नमो नमः श्वनेभ्यो मृगेभ्यश्च नमो नमः शाश्वतेभ्यश्च नमो नमः भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्रकेशाय च नमः सहस्राक्षाय गिरिशाय च शिवेष्टाय च नमो मीरुष्टमाय च कुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च सविते मोघ्याय च प्रथमाय च नमः आशिवे च शिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च वसवन्याय च नमो नालेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च पश्चाय च नमो मध्यमाय च बगलभाय च नमो जगन्याय च गुरुन्याय च नमो सोभ्याय च न्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमो पूर्वाय च खल्याय च नमो वन्याय च दक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुगेयाय च शुरताय च नमः शूराय च भवेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वर्तिने च सुताय। च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रविष्टाय च नमो निखङ्गिणे च गुरुमते च नमस्तीक्षणे कवे च युधिने च स्वायुधाय च सुधन्वने च नमः श्रुत्याय च मध्याय च नमः काट्याय च नीत्याय च नमः कुल्याय च सरस्याय च नमो यादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विद्याय च तव्याय च नमो मेघ्याय च नमो वर्ख्याय च वर्ख्याय च नमो वाक्याय च नित्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वर्याय च नमः प्रतरणाय चोदरणाय च नमः शीर्षाय च कुल्याय च नमः षष्ट्याय च वेन्याय च सकस्याय च नमः कीकुंशिलाय च चयनाय च नमः कवर्दिने च बलस्तये च नमः हिरण्याय च प्रवत्याय च नमो वृद्ध्याय च घोषाय च नमः च मीनाय च नमः वृद्ध्याय च नवेश्याय च नमः काट्याय च गैवरेशाय च नमः शुष्काय च नमः च नमः पापंसभ्याय च रस्याय च नमो लोप्याय च लभ्याय च नमः उर्व्याय च सूर्याय च नमः पर्णाय च पर्णशताय च नमः उद्गरुमाणाय च विघ्नते च नमः आदिदते च प्रविदते च नमः इकुरभ्यो धनुष्कभ्यश्च नमो नमो भ्रातृभ्यो देवानां कृतेभ्यो नमो शङ्करेभ्यो नमो विघ्नतेभ्यो नमः आननदेभ्यः द्रावे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानामेकां पशूनां माभिर्मारूरमोचनः किञ्चन इमा रुद्राय तपसे कवर्दिने च वीराय प्रभरामहे मतीः यथा सङ्कुष्टं ग्रामे अस्मिन्नातुरं जाते रुद्रशिवातनुः शिवा विश्वावेकजी शिवा रुद्रशिवसे परिणो रुद्रस्य तत्रकुरस्यैकस्य दुर्मतिरगायो परमे वृक्षायुधन्यदाय कृत्यं वसानाचरविनाकं विवृदावे विकृद्रविलोहिता नमस्ते अस्तु भगवा जाते सहस्राग्मुहेतयो नमस्मन्निव पन्तुता सहस्राणि सहस्रशो बाहुस्तव हेतया तासामीशानो भगवा पराचीनामुखाकृति असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम देखाग्वं सहस्रयोजने वदन्वान् चन्मसि अस्मिन् महत्यण्डवेऽन्तरिक्षे भवादिदेखाग्वं सहस्रयोजने वदन्वान् चन्मसि नीलग्रीवाः शतिकण्ठादिवग्वं रुद्रा उपश्रिताः देखाग्वं सहस्रयोजने वदन्वान् चन्मसि नीलग्रीवाः शतिकण्ठाः सर्वा अधः समाचराः देखाग्वं सहस्रयोजने वदन्वान् चन्मसि ये वृक्षे कुशकपिञ्जरा नीलग्रीवा विलोहिताः देखाग्वं सहस्रयोजने वदन्वान् चन्मसि ये भूतानामधिपतयो विशिखा सहवर्धिना देखाग्वं सहस्रयोजने वदन्वान् चन्मसि जे पदां पतिरक्षय एन वृद आयुर्यदा देखाग्वं सहस्रयोजने वदन्वान् चन्मसि ये तीर्थानि प्रचलन्ति शिखाहस्तानि कङ्गः देखाग्वं सहस्रयोजने वदन्वान् चन्मसि जेन्ने कुविद्यन्ति वात्रे कुविगोचलान्न देखाग्वं सहस्रयोजने वदन्वान् चन्मसि या एतावन्तस्य भूयाग्वं षष्ठदिशो रुद्रावितस्थिरे देखाग्वं सहस्रयोजने वदन्वान् चन्मसि नमस्ते तेभ्यो दशप्राचीर्दक्षिणा दशप्रतीचीर्दशोदीचीर्दशोढ्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते यन्ति कमो यस्य नो वेष्टि तमेकाञ्चं वेदतमा नमोऽस्तु दशप्रतीचीर्दशोदीचीर्दशोढ्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते यन्ति कमो यस्य नो वेष्टि तमेकाञ्चं वेदतमा दशप्रतीचीर्दशोदीचीर्दशोढ्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते यन्ति कमो यस्य नो वेष्टि तमेकाञ्चं वेदतमा ॐ स्वाहा ॐ भुवः ॐ भूः ॐ साम्बदा शिवार्पणमस्तु हरिः ॐ ॐ वयं सोमवते तमलतनुकुरुतः प्रजावन्तः सचेमहि एकदे रुद्रभागः सहस्राम्बिकया तञ्जुगा रुद्रभाग आगुस्ते पशुः अवरुद्रमधीमहि देवं त्रयम्बकं वत्ससस्कृतकानः श्रेयसस्कृतमानो व्यवसाय यादवेकजमसि वेकजङ्गवे स्वाय पुरुषाय वेकजं वा सुखं मेकाय मेके त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनामि। मृत्योर्मोक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनात् मोक्षीयमामुता एतते रुद्रावसन्तेन परोमुपतोति अवतत्तदन्वा पिनाकावसा कृत्तिवा ऐकुं चन्नाशिभूति शिवो नमस्ते अस्तु प्रजनाय सुप्रजास्वाय सुवीराय ओम साम्प्रदायिकार्पणमस्तु। हरिः ओम। ओम उग्राय भीमस्य ध्वन्तस्य दुनिश्च सा सर्वांशानि अग्नित्वं पशुपतिं सर्वं वदस्नाभ्यामीशानमञ्जनादेवमन्तापार्श्वेनोग्रं देवं वनिष्ठुनावशिष्टानु सिंहिनीकोशाभ्याम् उग्रं लोहितेन मित्रं पुंसौ मृत्येन द्रुतं दौर्वतेनेन्दं प्रकिटेन मरुतो बलेन साध्यान प्रमुदा भवस्य कण्ठ्यां रुद्रशान्तः पार्श्वं महादेवस्य जातस्य सर्वशिवनचुः पशुपते पुरीतद् लोमभ्यासाः लोमभ्यासाः तुजे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा महाकुंसेभ्यः स्वाहा महाकुंसेभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा वदभ्यः स्वाहा वदभ्यः स्वाहा रेतसे स्वाहा वायवे स्वाहा आयासाय स्वाहा वायसाय स्वाहा संजासाय स्वाहा वीर्यासाय स्वाहा ऊर्जासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तप्ते स्वाहा तप्ताय स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा कर्माय स्वाहा निश्चित्यै स्वाहा प्रायश्चित्यै स्वाहा वेददाय स्वाहा जमाय स्वाहा अन्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिव्यां स्वाहा ओम साम्बसदा शिवार्पणमस्तु। हरिः ओम। ओम च मे प्रेति च मे वृद्धि च मे दीति च मे कृतु च मे सरश्च मे श्लोकश्च मे स्वश्च मे श्रुति च मे ज्योति च मे स्वश्च मे जगेन कलबन्धं प्राणश्च मे मानश्च मे व्यानश्च मे सुश्च मे चित्तं च मे आदितं च मे वाक् मे मनश्च मे चक्षुश्च मे श्रोतं च मे दक्षिण च मे पदं च मे जगेन कलबन्धं ओजश्च मे सहस्र आत्मा च मे तनुश्च मे शर्म च मे वर्म च लिङ्गानि च मे स्त्रीणि च मे परोगं च मे शरीराणि च मे आयुश्च मे जरा च मे जगेन कलवन्ताम् ज्येष्ठं च मे आधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मे वश्च मे देवा च मे महिमा च मे परिमा च मे प्रतिमा च मे वर्किमा च मे द्रागिमा च मे वृद्धं च मे वृद्धिश्च मे जगेन कलवन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे जगेन कलवन्ताम् ऋतं च मे मृतं च मे लक्ष्मं च मे नाम यच्च मे जीवाच च मे दीर्घायुतं च मे नमस्तं च मे भयं च मे सुखं च मे शयनं च मे सुखाच मे सुजनं च मे जगेन कलवन्ताम् जत्ता च मे तथा च मे क्षेमा च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे जात्रं च मे सुश्च मे प्रसूश्च मे शीलं च मे लयश्च मे जगेन कलवन्ताम् स्वं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनस्यश्च मे बलश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यश्च मे जगेन कलवन्ताम् ऊर्श्च मे सुनिता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शब्दिश्च मे सुप्रीतिश्च मे कृतिश्च मे वृष्टिश्च मे जैत्रं च मे और्विद्यं च मे जगेन कलवन्ताम् रायश्च मे रायश्च मे पुष्टं च मे पुष्टि च मे विभू च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे पूर्वं च मे चितं च मे नं च मे शुच्च मे जगेन कलवन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे शुभं च मे सुपत्यं च मे रिद्धं च मे रिद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे जगेन कलवन्ताम् वीरयश्च मे यावाच मे माकाश मे तिलाश मे मुदगाश मे फलवाश मे प्रियङ्गवश मे नवश मे श्यामाकाश मे नीवाराश मे गोधूमाश मे मधुराश मे जगेन कलवन्ताम् असमाश मे मृगाश मे गिरियश मे पर्वताश मे शिखताश मे वनस्पतयश मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीतं च मे प्रभु च मे जगेन कलवन्ताम् अग्निश्च मे आपश्च मे विरुद्धश्च मे औषधयश्च मे कृष्णपत्याश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतिश्च मे जगेन कलवन्ताम् वस्य मे वसतिश्च मे शर्म च मे शक्तिश्च मे शश्च मे हेमश्च मे आदित्याश्च मे गतिश्च मे जगेन कलवन्ताम् अग्निश्च मे इन्द्रश्च मे। सोमश्च मा इन्द्रश्च मे सविता च मा इन्द्रश्च मे सरस्वती च मा इन्द्रश्च मे पूषा च मा इन्द्रश्च मे बृहस्पतिश्च मा इन्द्रश्च मे जगेन कलवन्तां मा मित्रश्च मा इन्द्रश्च मे वरुणश्च मा इन्द्रश्च मे दाता च मा इन्द्रश्च मे त्वष्टा च मा इन्द्रश्च मे मरुतश्च मा इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जगेन कलवन्तां मा पृथिवी च मा इन्द्रश्च मे अन्तरिक्षं च मा इन्द्रश्च मे द्यौश्च मा इन्द्रश्च मे समाश्च मा इन्द्रश्च मे नक्षत्राणि च मा इन्द्रश्च मे दिशश्च मा इन्द्रश्च मे जगेन कलवन्तां मा आगुंश्च मे रश्मिश्च मे दाभ्यश्च मे दिपतिश्च मा उपागुंश्च मे अन्तर्जामश्च मा ऐन्द्रावायवश्च मे मैत्रावरुणश्च मा आश्विनश्च मे प्रतिपत्तानश्च मे शुक्रश्च मे मन्दी च मे जगेन कलवन्तां मा आग्रणस्य मे वैश्वदेवस्य मे ध्रुवस्य मे वैश्वानरस्य मा ऐन्द्राग्निश्च मे महावैश्वदेवस्य मे मरुतक्रियाश्च मे निष्केवल्यस्य मे सावित्रस्य मे सारस्वतस्य मे पात्निपतस्य मे हारियोजस्य मे जगेन कलवन्तां मा सूर्यस्य मे तमसा च मे वायव्यानि च मे द्रोणकलशस्य मे द्रावणस्य मे दिक्पणस्य मे पूर्वस्य मा आनवनीयस्य मे वेदिस्य मे बलिस्य मे भवितस्य मे सुखाकारस्य मे जगेन कलवन्तां मा अग्निस्य मे धर्मस्य मे कस्य मे सूर्यस्य मे प्राणस्य मे सुमेधस्य मे पृथिवीस्य मे द्युतिस्य मे दितिस्य मे द्यौस्य मे कुलयाः सकवर्योदिशस्य मे जगेन कलवन्तां मा ऋतञ्च मे तपस्य मे संवत्सरस्य मे होरात्रे उर्वशी बृहद्रथन्तरे च मे जगेन कलवन्तां मा एकादशमे पञ्चमे पञ्चमे सप्तमे सप्तमे नवमे एकादशमे एकादशमे त्रयोदशमे चतुर्दशमे पञ्चदशमे पञ्चदशमे सप्तदशमे सप्तदशमे नवदशमे नवदशमे एकविंशतिशमे एकविंशतिशमे त्रयोविंशतिशमे त्रयोविंशतिशमे पञ्चविंशतिशमे पञ्चविंशतिशमे सप्तविंशतिशमे सप्तविंशतिशमे नवविंशतिशमे नवविंशतिशमे एकविंशतिशमे एकविंशतिशमे त्रयोविंशतिशमे जगेन कलवन्तां मा चतुर्दशमे अष्टौचमे अष्टौचमे द्वादशमे द्वादशमे ऊनशमे ऊनशमे विंशतिशमे विंशतिशमे चतुर्विंशतिशमे चतुर्विंशतिशमे अष्टाविंशतिशमे अष्टाविंशतिशमे द्वात्रिंशतिशमे द्वात्रिंशतिशमे षट्त्रिंशतिशमे षट्त्रिंशतिशमे चत्वारिंशतिशमे चत्वारिंशतिशमे चतुश्चत्वारिंशतिशमे चतुश्चत्वारिंशतिशमे अष्टाचत्वारिंशतिशमे जगेन कलवन्तां मा त्रैविंशमे त्रैविंशमे चत्वारिंशमे चतुर्विंशमे पञ्चाविंशमे पञ्चाविंशमे चतुर्दशमे चतुर्दशमे दुर्वाट्मे तुर्जोहि च मे जगेन कलवन्तां मा पशवाट्मे पशोहि च मा उषाट्मे वसाट्मे रिपच्चमे वेणुर्वाट्मे धेनुष्मे जगेन कलवन्तां मा पादाय स्वाहा प्रसवाय स्वाहा विजाय स्वाहा कृते स्वाहा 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 मुक्ताय स्वाहा मुक्ताय वैनागं शिलाय स्वाहा विनागं शिलाय स्वाहा मुख्याय मोहनाय स्वाहा पुलस्यपते स्वाहा अधिपते स्वाहा प्रजापते स्वाहा तेराणमित्रा जनता सिजमना ऊर्जेत्वा पृष्ठेत्वा प्रजानन्तो अधिपत्याय आयुर्जगेन कल्पतां प्राणो जगेन कल्पतां चक्षुर्जगेन कल्पतां श्रोत्रं जगेन कल्पतां वाग्जगेन कल्पतां मनो जगेन कल्पतां आत्मा जगेन कल्पतां ब्रह्मा जगेन कल्पतां ज्योतिर्जगेन कल्पतां पुरुषजगेन कल्पतां कृष्णजगेन कल्पतां जगेन कल्पतां स्तोमस्य यजुषेक्षसां च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमविश्वाहा। ॐ साम्ब सदा शिवार्पणमस्तु। हरिः ॐ। ॐ ऋतं प्रपद्ये मनुगतुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः सूत्रं प्रपद्ये वागुजः सहुजो मयि प्राणापानो जन्मे चित्रं चक्षुषो हृदयस्य मञ्जो वातितृणं बृहस्पतिर्मे तद्ददातु सन्नो भवतु भुवनस्य जगत्पतिः। ॐ भूर्भुवः स्वः कयानशित्र सदा वृतः सदा कया सतिष्ठया वृता कस्त्वा सत्यो मदनात्मनिष्ठो मत्सदन्तसः विराजितार्जीवसु अविगुणः सखिना भक्ता चरितृणां मानसं भवश्रुतिभिः कया तुन्या उद्याविधि प्रबन्धसे कया सूत्रेभ्य आवरणमिन्द्रो विश्वस्य राजति तन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः सन्वरुणः सन्नो भवत्वर्यमः सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पौरातो सन्नस्तपतु सूर्यः देवः पर्जन्यो अभिवरेगतो अहानिशं भवन्तु नः सकुं रात्रिः प्रतिजीयताम् सन्ना इन्द्राग्नि भवतामहोभिः सन्नः इन्द्रावरुणा रातहव्या सन्ना इन्द्रापूर्णा वारिसातं समिन्द्रा सोमा सविताय सञ्जोः सन्नो देवी रविषया आपो भवन्तु वीतैः सञ्जो रविस्रवन्तु नः स्योना पृथिवीनो भवानिकराणि गच्छानः सर्वसर्वताः आपो हितामयो भवतां मुक्तिं ददातन महेरणाय गच्छते जोवासुतमो रसतसभाजयनः उषितेव मातरः तस्मारङ्गमानभोजस्सक्षया इति नुमत पापोजनयथा जनः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोपजया शान्तिर्वनस्पतयः शान्तिर्विश्वे। देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा वा शान्तिरेति। मामित्रशिवाचक्षुषा सर्वाणि भूतानि समीक्षन्तां मामित्रस्य चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहि। ऋते सन्तसि दिव्या संज्योति सन्तसि दिव्या सम्मानमस्ते हर्षे सूचिते नमस्ते हस्त्वर्जिते अन्यासे समत्तमन्तु हीतयः पावको सद्मभ्यं शिवो भव। नमस्ते अस्तु विद्युते नमस्ते सर्वेन्नवे नमस्ते भगवन्नस्तु यतः स्वसमीयते यतो यतः समीयते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः मित्र्यान् आपोदयः सन्तु विमित्र्या तस्मिन् सन्तु दोष्मान् द्विष्टिकञ्चयं जुग्मः तच्चक्षुर्देव तं पुरस्ताच्चुक्कमुच्चरः पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं पप्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्। ॐ साम्ब सदा शिवार्पणमस्तु। हरिः ओम्। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पयो मदीपो पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम्। ॐ विष्णोरणाटमसि विष्णोः सर्वेशो विष्णोः शिवरसिष्णो जगो शिवैष्णवमसि। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः। भवे भवे नातिभवे भवस्मां भवो भवाय नमः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्पिकरणाय नमो बलविकरणाय नमो बलाय नमो कल्पप्रमदनाय नमः सर्वभूतनन्दाय नमो मनोन्मनाय नमः। ॐ अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मादिविकर्ब्रह्मोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ शिवो नाम श्रीसतीदेवता नमस्ते अस्तु मामाहि त्वं निवर्तयाम्यायुरेणाध्याय प्रजननाय राय श्लोकाय सुप्रजाय सुवीजाय। ॐ विश्वानि देव सवितरदुरितानि परासु प्रजन्नतनासुव। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिः वनस्पतयः शान्तिर्विश्वे शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेति। ॐ सर्वेषां वायुकविदनात्मं रसोजसाम सर्वेषां वेदमेतद्वेदनात्मं रसेनाभिषिञ्चति। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु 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 सर्वारिष्ट शान्तिर्भवतु। अनेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर महारुद्रः महाकालः प्रियतां नमः। ॐ साम्ब सदा शिवार्पणमस्तु शिवार्पणमस्तु। ॐ साम्ब सदा शिवार्पणमस्तु। नमः पार्वतीपतये हर हर महादेव। ॐ मनोज्योतिर्ज्योतिर्मानसरस्वतीर्जगमिमं तनोदयेकं जगं जमिमं ददातु। एषे देवासंयमादयन्तामो प्रतिष्ठ। ॐ प्रियाय नमः। ॐ अभूयग्निः समिधा जनानां प्रतिधेनुमिवाय श्रीमुखासं जयवा इव प्रभयामोचिहाराः प्रभानवः सहस्रतेनासमच्च। ॐ श्रीते स्वाहा। ॐ मूर्धानन्दिवो हरतिं प्रदिव्या वैश्वानरमृतः आजातमग्निं कविगुं सम्राजमदितिं जनानामासन्ना पात्रं जनयन्त देवाः। ॐ शिखायैव कट। ॐ मरुते परमणा साधयामि सोमस्त्वा राजामृतेनानुवसम् पुरोर्वरीयो वरुणसे कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ कवचाय हुं। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्वातस्तं बाहुभ्यां धमति सम्पदर्ते द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय। ॐ मानसो। लोके तनये मानयायुमानो गोकुमानो अश्वे पुरीरिकः मानो वीरान् रुद्रवामिनो मदिराविषमन्तः सतमे त्वा हवामहे। ॐ अस्त्राय पट। ॐ ध्याये नित्यं महेशं रजतकिरीटं चारुचन्द्रावतंसं रत्नाकलगोजलाङ्गं परशुमृगवरावीतिहस्तं प्रसन्नं पद्मासीनं समन्ताकृतममरगणैराकृतिं वसानं विश्वाद्यं विश्ववन्दं निखिलभयानं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपते हर हर महादेव। आगे जने फूल बेल पत्ती उतार के सब उत्तर दिशा की तरफ रखें। टाइम पे जाने दीजिए, आप थोड़ा धीरे चलें, आप लोग जल से स्नान, अभी जल से स्नान तो करा, हाथ धो पहले, ॐ तस्मात् सर्वतः संवृतं प्रगपदाज्यं प्रसूस्ताञ्चक्रीवायव्यानारण्याग्राम्याच्छति। ॐ भूर्वस भगवते साम्ब सदाशिवाय नमः। जलस्नानं समर्पयामि। ॐ ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरित। ॐ भूर्वस भगवते साम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालचास्विनः तीर्थः सेकाचोरुणस्ते रुद्राय पशुपतये शंकर जी के साथ में जूता पकड़ो, जलेरी सही पहले उनको निकालो, जलेरी को धोएंगे, निकालो पहले वो निकालो, शंकर जी निकालो, पंडित जी है। हाँ हाँ ठीक है। मुझे हवन हो गया। ये पानी काम करें, कटोरी में पानी निकाल, वो कटोरी नहीं दूसरी वाली कटोरी। हाँ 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 कोई नहीं निकाल, थोड़ा सा निकाल, आधी कटोरी बनाए क्या?